व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य विचारः चलति। तत्र पंचमाध्यायस्य प्रथमपादः द्वितीयपादः पूर्वदिने तृतीयपादश्चापि पूर्णतां गतः। अद्यतः चतुर्थपादस्य विषये विचारः प्रचलति। अद्य पादशतस्य संख्यादेर्वीप्सायां वुन् लोपश्च स्थूलादिभ्ये प्रकारवचने कन् अनत्यन्तगत उक्तात् न सामि वचने अषडक्षाशितं ग्वलं कर्मालं पुष्पाद्युत्तरपदात् खः एतानि सूत्राणि अद्य विचारितानि स्युः। तत्र पूर्वं पादशतस्य संख्यादेर्वीप्सायां वुल्लोपश्च इति सूत्रविषये विचारः क्रियते। अत्र काशिकाकारः एतस्मिन् सूत्रे स्वकीयं विचारं प्रस्तौति। व्याख्याति च सूत्रम्। पादशतान्तस्य संख्यादेः प्रातिपदिकस्य वीप्सायां द्योत्यायां वुन् प्रत्ययः भवति। प्रत्ययसंयोगेनैव च अन्तस्य लोपः भवति। यद्यपि अन्तस्य लोपः यस्येति च इत्यनेनापि सिद्धः, पुनः अत्र अन्तस्य लोपविषये अत्र कथम् अत्र विधानं कृतं वर्तते इति विषये प्रश्नः कश्चन भवितुम् अर्हति। तद्विषये काशिकाकारः व्याख्याति यस्येति लोपेनैव सिद्धे पुनः वचनम् अनैमित्तिकार्थम्। अर्थात अनेन सूत्रेण यः लोपः भवति अन्तस्य तस्य कश्चन तत्र किमपि निमित्तं न भवति। किन्तु यदा स्येति च इत्यनेन सूत्रेण लोपः भवति तर्हि विभक्तौ परे तस्य लोपः, प्रत्यये परे तस्य लोपः भवति। अतः प्रत्यये परे तस्य लोपस्य सत्वात् सलोपः अत्र नैमित्तिकः भवति। अयं तु अनेन सूत्रेण यः लोपः क्रियते स अनैमित्तिकः वर्तते। अतः एव अत्र कथयति पुनर्वचनम् अनिमित्तिकार्थम्। यस्योति लोपः परनिमित्तकः। परनिमित्तकः स्यात् तर्हि किं भवितुम् अर्हेत्? तर्हि अत्र अचः परस्मिन् पूर्वविधौ इति सूत्रेण परनिमित्तोजादेशः स्थानिवः स्यात्। तो अत्रापि परनिमित्तस्य तस्य यस्येति च इति सूत्रेण कृतस्य लोपस्य स्थानिवद्भावात् तत्र कार्यहानि भवितुम् अर्हति। क्व कार्यहानि भवितुम् अर्हति? यदा अत्र पादशब्दात् यदा अत्र षष्विभक्ति भवति, पादः पत् इति सूत्रेण तत्र पादस्य स्थाने पत् इति आदेशः भवति, स न स्यात्। कथं न स्यात्? तस्य स्थानिवद्भावात्। यदा तस्य स्थानिवद्भावः स्यात् तर्हि तत्र अकारः विदृश्येत, अतः तत्र न भवितुम् अर्हति। तो तस्य स्थानिवद्भावात् पादापति पद्भावः न स्यात्। अस्य तु अनैमित्तिकत्वात् न स्थानिवत्वम्, यतोहि अयं लोपः अनिमित्तिकः वर्तते। अतः परनिमित्तोजादेशत्वेन तस्य ग्रहणमप्येव न स्यात्, तर्हि स्थानिवत्तापि न भवितुम् अर्हेत्। अतः अत्र पृथक्तया अन्त्यलोपः अत्र कथितः वर्तते। यदा द्वौ पादौ ददाति
इति विग्रहे अत्र द्विपाद इति शब्दः भवति, ठन् प्रत्ययः भवति, द्विपाद ठन् इति भवति, ठ इत्यस्थाने इक आदेशः भवति। अत्र इक तत्र इक इति परे पादस्य पादघटकस्य अकारस्य अत्र अनेनैव सूत्रेण लोपे स्थानोद्भावात् भावाभावात् पादापतिन पदादेशे द्विपदिका इति भवति स्त्रीत्व विवक्षायां। यतोहि अत्र स्त्रीत्व तत्र दिगु इत्यत्र अकारान्तोत्तर पदः दिगुः स्त्रियाम् इष्टे इत्यनेन अत्र इष्टित्वं स्यात्, तेन द्विपदिकां स्यात्। द्वेदेशते ददाति इति द्विशतिकां ददाति। अर्थात् तातोरोत्तर पदसमाहारे च इति सूत्रेण अत्र समासः भवति, ततः प्रत्ययः भवति इति एवं ज्ञातव्यम्। अत्र दिगु समासः वर्तते, द्वौ पादौ अत्र एवं रूपेण अत्र वक्तुं शक्यते। द्वौ पादौ इति द्विपदिका द्विशतिका इति भवति। स्वभावाच्च बुन् प्रत्ययान्तं स्त्रियामेव वर्तते। स्वभावतः बुन् प्रत्ययान्तं तत्र स्त्रियामेव वर्तते इति कथनस्य आशयः। तो अत्र बुन् प्रत्ययः वस्तुतः अत्र बुन् प्रत्ययः भवति। बुन् इत्यस्य अक् इति आदेशः, क्षम्यतां, द्वौ पादौ ददाति इति द्विपदिकां ददाति। अत्र बुन् प्रत्ययः भू इत्यस्थाने अक् इति आदेशः द्विपदक इति भवति आदेशे। स्त्रीत्वविवक्षायां यदा टाप् भवति तदा प्रत्यात्कात् पूर्वम् इदाप्य सुपः इत्वे सति द्विपदिका त्रिपदिका द्विशतिका इत्यादि एवं प्रयोगाः वर्तन्ते। तैतार्थी समासः ततः प्रत्ययः। स्वभावाच्च बुन् प्रत्ययान्तं स्त्रियामेव। स्वभावतः अत्र बुन् प्रत्ययः अत्र स्त्रीलिङ्गत्वेन अत्र स्वीकृतः वर्तते। पादशतस्य इति किम्? पादशतस्य इत्युक्तं वर्तते। पादशब्दात् शतशब्दात् अत्र कथितमस्ति। कथं? संख्यादेः, अर्थात् संख्यादिः यः पादान्तः शब्दः शतान्तः शब्दः तथा भूतः यः तथा भूतं यत् प्रातिपदिकं तस्मात् वीप्सायाम् अत्र ज्योत्यायाम् ऊन् प्रत्ययः भवति इति सूत्रार्थः वर्तते। तो द्वौ माशौ ददाति, अत्र न पादशब्दः वर्तते न तु शतशब्दः, अतः अत्र भवति। संख्यादेः पादं पादं तत्र संख्यादित्वं नास्ति, अतः अत्र वीप्सायां सत्यामपि न भवति अत्र ऊन् प्रत्ययः। एवं वीप्सायाम् इति कथम् उक्तं? द्वौ पादौ ददाति यदा उच्यते तदा अत्र एवं द्वेशते ददाति, तत्र वीप्सा नास्ति, अतः अत्रापि ऊन् प्रत्ययः भवितुमर्हति। पादशतग्रहणम् अनर्थकम् अन्यत्रापि दर्शनात्। वस्तुतः अत्र पादशतग्रहणम् अत्र आवश्यकं नास्ति, यतोहि अन्यत्रापि तथा प्रयोगः दृश्यते। अतः अत्र संख्यादेर्वीप्सायां बुन् लोपस्य इति वक्तुं शक्यते। तेन द्विमोदकिकां ददाति त्रिमोदकिकां ददाति इत्यस्य प्रयोगस्य सिद्धिर्भवति। तो एवं रूपेण अत्र एतस् सूत्रस्य व्याख्यानं काशिका ग्रन्थे कृतं वर्तते। पश्यामस्तावद् वयं भाष्यग्रन्थे कीदृशः विचारः अतः भाष्यकारः अधिकं न विचारयति, केवलम् एतदेव कथयति यत् पादशतग्रहणम् अनर्थकं वर्तते अन्यापि तथा दर्शनात्। तत्र अनर्थकम् इति कृत्वा अन्यत्रापि तथा दृश्यते, यथा द्विमोदकिकां ददाति, यत्रापि मोदशब्दादपि वर्तते। तो अनेन किं सिद्ध्यति? एतद्विषये कैयटः किञ्चित् व्याख्याति। स कथयेत् द्वौ माशौ ददाति इत्यादौ अतिप्रसंगो न भवति अनभिधानात्। यस्य इति लोपेन सिद्धे पुनः लोप विधानं परनिमित्तकत्वार्थं तेन लोपस्य अस्थानिकत्वात् द्विपदिका इत्यादि पादपति तद्भावः सिद्ध्यति। सह विधाने ही तत्त्वं न नियमतः पूर्ववर्ती बुद्धि विषयस्यैव निमित्तत्वात् दिनकिरणव्यो रचि इति सूत्रे भाष्ये स्पष्टम्। तात्पर्यम् इदं वर्तते भाष्यस्य कैयट ग्रन्थस्य यत् अत्र द्विपाद अन्यत्रापि मोदक इत्यादि शब्दे भी तथा दर्शनात् फलतः येषु शब्देषु विषये
बुन प्रत्ययः एवं रूपः दृश्यते। किंतु येषां ग्रहणं तथा नास्ति, कुत्रापि तादृशः प्रयोगः न वर्तते, तद् विषये प्राप्नुयात्, तर्हि किं करणीयम्? तर्हि अत्र पादशतस्य ग्रहणम् अकृत्वा तद्विषये एवं चिन्तनीयम्, यस्मिन् विषये एवं भूतः प्रयोगः दृश्यते तत्र अनेन सूत्रेण कार्यं भवति, बुन प्रत्ययः भवति संख्यादित्वात्, संख्यादि शब्दात्। तस्मात् यत्र च न दृश्यते तद्विषये तस्य प्रवृत्तिः न भवति। कथं न भवति प्रवृत्तिः? तथा भूतानां प्रयोगाणाम् अनभिधानात् इति वक्तुं शक्यते। अस्माकम् एतद्विषये विचारः वर्तते यद् पादशतग्रहणं तत्र यत्र संख्यादि प्रातिपदिकात् यस्मादपि प्रातिपदिकात् गुण प्रत्ययः अन्त्यलोपश्च विहितः दृश्यते, तेषां शब्दानाम् अत्र पादशतशब्देनैव उपलक्षणत्वात् ग्राह्यम्। तो पादशत शब्दः तथा भूतानाम् अपि संख्यादीनां शब्दानां ग्राहकः भवति उपलक्षणत्वात्, यत्र गुण प्रत्ययः दृश्यते। यथा अत्र द्विमोदकिका इति प्रयोगः अत्र भाष्यकारेण विहितः। काशिकाकारेणापि द्विमोदकिका त्रिमोदकिका इत्येव रूपेण प्रयोगम् अत्र उपन्यस्तवान्। तो एवं यत्र प्रयोगः दृश्यते तत्र तस्यापि ग्रहणं करणीयम्। तेन किं स्यात्? यत्र दृश्यते तेषामेव उपलक्षणं भवति, तेषामेव ग्रहणं स्यात्, यत्र दृश्यते तेषां ग्रहणमेव न स्यात् इति पक्षः भाष्यकारस्य आशयं सूचयति इति वक्तुं शक्यते। अतः एतद् वक्तुं शक्यते इति भाष्यतात्पर्यं मत्वा इत्थं व्याख्यातुम् अर्हामः। अग्रे सूत्रं वर्तते स्थूलादिभ्यः प्रकारवचने कन्। एतत् सूत्रं कथयति यत् स्थूलादिशब्देभ्यः प्रकारवचने, प्रकारवचने इत्युक्ते विशेषणवचने, विशेषणकथनं यदा विशेषणं कथयति तदा तत्रापि कन् प्रत्ययस्य उपसंख्यानं करणीयं, कन् प्रत्ययोपि भवति इत्यर्थः। कन् प्रकरणे चञ्चत् बृहतोः उपसंख्यानम्। अत्र कन् प्रकरणे अर्थात् कन् प्रत्यय विधाने चञ्चत् शब्दस्यापि ग्रहणं भवति, बृहत् शब्दस्यापि ग्रहणं भवति। कन् प्रकरणे चञ्चत् बृहतोः उपसंख्यानं कर्तव्यम्। संख्यानं कर्तव्यम् इत्युक्ते ग्रहणं करणीयम्। अत्र चञ्चत् इति शब्दः सादृश्यस्य द्योतकः भवति। तो सादृश्य द्योतकार्थे अत्र कन् प्रत्ययः, अतएव एतद् विशेषणवाची भवति एतत् पदम्। अचञ्चन्नपि यथा कथञ्चित् लक्ष्यते, तो अचञ्चन्नपि अचञ्चन् यत् वर्तते, यश्च यश्चञ्चन्निव लक्ष्यते, चञ्चनी प्रतीयते, सोऽपि चञ्चत् कः भवति। यथा मणिः स्यन्दमानप्रभत्वात्, स्यन्दमानप्रभत्वात् इत्युक्ते अत्र मणि इत्यस्य विषये प्रयोगः एतस्य भवति चेत् तर्हि अत्रापि कन् प्रत्ययः भवति चञ्चत् शब्दात्, तेन चञ्चत् कः भवति, बृहत् शब्दात् कन् प्रत्यय बृहत् कः भवति। तो अबृहन्नपि बृहन्निव प्रसृत प्रभवात् यः दृश्यते स बृहत् कः इति कैयटः एतस्य व्याख्यानं करोति। एवं अचञ्चन्नपि यश्चञ्चन्निव लक्ष्यते स चञ्चत् कः। एवं
अत्र अनयोः प्रयोगयोः विचारः अत्र कृतः वर्तते चञ्चत्कः अथ च अत्र अबृहन्यपि बृहन्निव प्रसित प्रभावात् यः दृश्यते सः एवं रूपेण वर्तते तस्य कृते बृहत्कः इति अबृहन्नपि बृहन्निव प्रकृत प्रभावात् यो दृश्यते स बृहत्कः। तो बृहत् शब्दात् चञ्चत् शब्दात् तत्र कन् प्रत्ययः सञ्जातः वर्तते। अग्रे तावत् विचारः भवति अनत्यन्तगतौ तात इति सूत्रं वर्तते। अत्र एतस्य विषये पूर्वं वयं काशिकाग्रन्थं पश्यामः। काशिकाग्रन्थे कथं विचारः भवति। स्थूलादिभ्यः प्रकारवचने कन् इति सूत्रविषये पूर्वं विचारः भवति। यस्य विषये भाष्ये आगतम् अस्ति यत् स्थूलादिभ्यः प्रकारवचने द्योत्ये कन् प्रत्ययः भवति। अत्र जातीयर प्रत्ययस्य अपवादः भवति। अत्र प्रकारः नाम विशेषः। स्थूलप्रकारः स्थूलकः, अणुप्रकारः इति अणुकः, माशप्रकारः इति माशप्रकारकः एवं भवति। अत्र यथा पूर्वं कथितमस्ति कन् प्रकरणे चञ्चत् शब्दस्य बृहत् शब्दस्य ग्रहणं करणीयं तेन चञ्चत् प्रकारः चञ्चत्कः, बृहत् प्रकारः बृहत्कः इति रूपं भवति कन् प्रत्यये सति। अत्र चञ्च बृहयोः इति केचित् एवं रूपेण पठन्ति। अर्थात् चञ्च शब्दः बृह शब्दः अत्र पुल्लिङ्गः अथ च अकारान्तः इति केचिन् वदन्ति। तेषां विषये चञ्चकः बृहकः इति उदाहरणानि। एवमेव अत्र अग्रे कथयन्ति चञ्च बृहयोः इति केचित् तेषां चञ्चकः बृहकः इति उदाहरणं द्रष्टव्यं। स्थूल अणु मास इषु कृष्ण तिलेषु यवव्रीहिषु पाद्यकालावदातासुरायां गोमूत्र आच्छादने सुराया अहौ जीर्णं शालिषु पत्रमूले समस्त व्यस्ते कुमारी पुत्र कुमारः श्वशुरः मणि स्थूलादि। अर्थात एतस्य तात्पर्यं भवति स्थूलादिगणे केषां केषां पाठः वर्तते। तो स्थूलादिगणे स्थूल अणु माश ईशु कृष्ण तिल यव व्रीहि पाद्य कालावदाताः सुरायाम् अत्यंत। तो एवं एतेषां शब्दानाम् अत्र चर्चा आयाति। पाद्य कालावदाताः एते शब्दे सुरायाम् अत्र प्रयुक्ताः भवन्ति। गोमूत्र शब्दः आच्छादन विषये, सुराया अत्र अहि विषये, जीर्ण शब्दः शालिष विषये, पत्र शब्दः पत्र मूले व्यस्त समस्त व्यस्ते पत्र शब्द मूल शब्दः अत्र व्यस्त समस्त विषये, कुमारी पुत्रः अत्र कुमार शब्दः श्वशुर मणि एवं स्थूलादीनाम् एतेषां चिन्तनं वर्तते। अत्र विषये यथा पूर्वमेव उक्तम् आसीत् कन् प्रकरणे चञ्चत् बृहतोः उपसंख्यानं भवति तेन चञ्चत्कः बृहत्कः इत्यादि प्रयोगाणां सिद्धिः स्यात्। अतः अनयोः अपि स्थूलादिग्रहणे पाठः स्वीकरणीयः इति भाष्यकारस्य आशयः। अग्रे सूत्रं यद् वर्तते अनत्यन्तगत उक्तात् तद्विषये अत्र उच्यते अत्यन्तगतिः इत्यस्य अर्थः भवति यतोहि अनत्यन्तगति इति लिखितं वर्तते अनत्यन्तगत उक्तात्। तर्हि अनत्यन्तगतौ इत्यस्य प्रकृतिः का भवति अत्यन्तगतिः। अत्यन्ता गतिः यस्य सा अत्यन्तगतिः अर्थात् अशेष सम्बन्धः। अत्यन्तगतेः अभावः यदा एवं विग्रहः क्रियते तदा नय समासे कृति अनत्यन्तगतिः इति रूपं भवति। अनत्यन्तगतौ गम्यमानायां ता प्रत्ययान्तात् कन् प्रत्ययः भवति। तो एवं तस्य विषये अत्र अयं जनः तत्र एतद् विषये जानाति पृच्छति वा।
अनत्यन्तगतो गम्यमानायाम् तान्तात् तप्रत्ययान्तात् कन् प्रत्ययः भवति यदा अत्र भिन्न इति शब्दः वर्तते, छिन्न इति शब्दः वर्तते। तो भिन्न शब्दात् छिन्न शब्दः तप्रत्ययान्तः वर्तते। अत्र अनत्यन्तगतौ इत्यर्थे अत्र कन् प्रत्ययः भवति, तेन भिन्न एव भिन्नकः छिन्न एव छिन्नकः इति जायते। अनन्तगतौ एतस्य कथनात् अत्र यत्र अनत्यन्तगतेः प्रतीति भवति तत्र कन् प्रत्ययः जायते, यथा भिन्नकः छिन्नकः इत्यत्र। यत्र अत्यन्तगतिः तत्र उच्यते तद्विषये अत्र क्ता प्रत्ययान्तात् क प्रत्ययो यथा भिन्नकः भिन्न एव भिन्नकः छिन्न एव छिन्नकः। अनत्यन्तगतौ इति भिन्नं छिन्नम्। अत्र अनत्यन्तगतौ गतिर्नास्ति, तत्र सामान्यरूपेण गतिः भवति, चिन्तनं वर्तते। एवं रूपेण एतत्सूत्रस्य विषये भाष्ये विचारः आगतः, काशिकायां विचारः समागतः। भाष्यकारः अत्र केवलं चिन्तयति यत् अनत्यन्तगतौ उक्तान्तं तान्तान्तम् आदाय पूर्वे प्रतिषिद्धम्। अनत्यन्तगतौ तान्तम् तादादयः भवन्ति पूर्वप्रतिषेधेन। किं भवति? तान्तात् तमादयः भवन्ति इति भाष्यकारः कथयति। कथं भवन्ति? पूर्वप्रतिषेधेन। अनत्यन्तगतौ तान्तात् कन् भवति इत्यस्य अवकाशः भवति अनत्यन्तर्गतेः वचनं प्रकर्षस्य आवचनं, यथा भिन्नकं छिन्नकम् इति। तमादीनाम् अवकाशः भवति प्रकर्षस्य वचनं यत्र अनत्यन्तगतेः वचनं भवति, पठुतरः पठुतमः। एवं उभय वचने प्राप्नोति भिन्न तर्कम छिन्न तर्कम, अत्र उभयोः प्राप्तिर्जायते। तत्र तमादयः भवन्ति पूर्वे, तत्र तमादि प्रत्ययः अर्थात तम प्रत्ययः अत्र भवति पूर्वप्रतिषेधमादाय। तो भेदस्य प्रकर्षस्य तो एवं अत्र उच्यते यत् यह अत्र अनत्यन्तगतौ तान्तात् तमादयः भवन्ति। अनत्यन्तगतौ तान्तात् प्रत्ययान्तात् तमादयः प्रत्ययाः पूर्वप्रतिषेधेन भवन्ति। अतएव अत्र किं जायते? अत्र तान्तात् अत्यन्तगतौ तान्तात् कन् प्रत्ययः भवति इत्यस्य अवकाशः भवति अनत्यन्तर्गते वचनं प्रकर्षस्य कथनं भवति, यथा भिन्नकं छिन्नकम्। तमादीनाम् अवकाशः भवति प्रकर्षस्य वचनं यत्र अनत्यन्तगतेर् अकथनं वर्तते, तत् स्थूलतरः पठुतरः। अतः सामान्येन अत्र उभयोः कथनं यत्र वर्तते, उभय वचने विषये प्राप्नोति, तदा उच्यते भिन्नतर्कं छिन्नतर्कम्। तो एवं रीत्या अत्र विचारः भवति तमादयः भवन्ति प्रतिषेधेन। तो एवं रीत्या अत्र एतस्य सूत्रस्य विषये विचारः सञ्जातः। अग्रे अत्रैव वार्तिकम् अपि वर्तते, तदन्ताच्च स्वार्थे कन् वचनं, तदन्ताच्च स्वार्थे कन् प्रत्ययः भवति, यथा क्तान्तम् उक्तान्त शब्दो भवति भिन्न इति छिन्न इति, ततः तरप् प्रत्यय कृते सति भिन्न तर्कं छिन्न तर्कम् इति रूपं जायते। एवं रूपेण अत्र भाष्येऽपि एतत् सूत्रस्य विषये चिन्तनं वर्तते। अग्रे तावत् सूत्रमस्ति नसामि वचनम्। एवं तत्र क्षम्यतां, तत्र एतद् विषये अत्र तत्र कैयट ग्रन्थोऽपि विचारणीयः वर्तते।
भिन्न तर्कम इति प्रतीकमादाय अत्र काशिका प्रदीपकारः कथयति भेदस्य प्रकर्षानन्त्यत्यगत्योः युगपद्विवक्षायां पूर्वप्रत्यक्षात् तरपि कृतयुक्तान् तत्त्वाभावात् कन न प्राप्नोति इत्याह। अर्थात भेदस्य प्रकर्षानत्यन्तगत्योः युगपद् पूर्व प्रतिषेधात्, तो भेदस्य प्रकर्षान अत्यन्तगत्योः युगपद् विवक्षायां भेदस्य प्रकर्षानत्यन्तगावोः युगपद् विवक्षायां प्रतीतिः प्राप्नुयात्। एतदर्थमेतत् सूत्रं वर्तते। तमादिनामोकाशः प्रकर्षस्य वचनम् अनत्यन्तगतेः अवचनम् अत्यन्तगतेः तत्र कथनं नास्ति। पटुतरः पटुतमः एवं दृतरः इत्यादि भवति। यत्र उभयवचन वर्तते तत्र उभयं प्राप्नोति, भिन्नतर्कं छिन्नतर्कं। तमादयः भवन्ति पूर्वविषेधेन, अतः तम आदयः प्रत्ययः पूर्वविषेधेन भवन्ति। तत्र एवं अत्र एतस्य विषये विचारः तर्ककयटेनापि विहितः। अत्र तदन्ताच्च इति प्रतीकमादाय कथयति स्वार्थः पुनरत्यन्तगतियुक्त एव न तु शुद्धे हि स्वार्थे कनि सति अनत्यन्तगतिर्न द्योतिता स्यात्। अत्र अतः तत्र स्वार्थः पुनः अत्यन्तगतियुक्तः एव, स्वार्थः एव अत्यन्तगतियुक्तः भवति, न तु शुद्धः। शुद्धे हि स्वार्थे कनि सति अनत्यन्तगतिर्न द्योतिता स्यात्। नन्वेष स्वार्थमात्रे कन् प्रतिपादितः दृश्यते चासौ। यथैवं सूत्रम् अभिन्नतर्कं भवति, बहुतर्कं व्याप्यते, सुकरतर्कं मन्यते, एवं तर्हि न साम्यवचने इति प्रतिषेधेन स्वार्थिकः कन् अस्ति इति ज्ञाप्यते। तेन साम्यकृतादिभ्यः अनत्यन्तगतवक्तात् इत्यस्य कनः अप्रसंगः स्यात्। एवं रीत्या अत्रापि विचारः अत्र भाष्यग्रन्थे कैयटेनापि कृतो वर्तते। एतद्विषये अत्र अग्रे न साम्यवचने इति सूत्रं वर्तते। साम्यवचने प्रतिषेधानर्थक्यं प्रकृत्यभिधात्तात् इति भाष्ये यत् उक्तम् ततः पूर्वं काशिकाग्रन्थे वयं विचारयामः। काशिकाकारः अत्र किं कथयति? काशिकाकारः कथयति साम्यवचने उपपदे तान्तात् कन् प्रत्ययः न भवति। अर्थात् साम्य कथन शब्दे उपपदत्वेन अत्र उच्यमाने। अत्र किं भवति? तत्र उच्यते साम्यवचने उपदेक्तान्तात् कन् प्रत्ययः भवति साम्यकृतं साम्यभुक्तं। वचनग्रहणम् अत्र पर्यायार्थं वर्तते। कथं भवति? अर्धकृतं नेमकृतम् इत्यपि वर्तते। सविद्धावने साम्यवचने इति लिखितं वर्तते। साम्यवचने प्रतिषेधार्थं साम्यवचने प्रतिषेधानर्थक्यं प्रकृत्या विहितत्वात् इत्युक्तं वचने। वचनग्रहणं किमस्ति? किमर्थम् अस्ति? पर्यायार्थम् उभयत्र वचनग्रहणं पर्यायार्थं वर्तते। किन्तु अत्र वचनग्रहणं क्रियते, वचनग्रहणस्य यत् स्वरूपम् एवं अग्रे तावत् वर्तते। वचनग्रहणस्य स्वरूपं पर्यायार्थम् अर्धकृतं नेमकृतम् इत्यनयोः अपि ग्रहणं भवति। साम्यवचने प्रतिषेधानर्थक्यं, साम्यवचने तत्र प्रतिषेधस्य अनर्थक्यं वर्तते। कथं? प्रकृत्या अभिहितत्वात्, प्रकृत्यैव तस्य कथनं जातम्। एवं तर्हि नैव अयम् अत्यन्तगतौ विहितस्य करः प्रतिषेधः। अत्यन्तगतौ सूत्रस्य एवं उच्यते कि साम्यवचनं
स्वामी वचने प्रतिषेधानर्थक्यं प्रकृत्याभिहित प्रकृतस्य अर्थस्य प्रकृतेः कथनात् एवं तर्हि नैव अयम् अनत्यन्तगतो विहितस्य कनः प्रतिषेधः तत्र एवं चिन्तनमस्ति। स्वामी वचने प्रतिषेधानर्थक्यं प्रकृत्या अभिहितत्वात् प्रकृत्या तस्य विधानं कथनं भवति। एवं तर्हि नैव अयम् अनत्यन्तगतो विहितस्य कनः प्रतिषेधः तस्मिन् विषये चिन्तनम् अत्र कृतमस्ति। अत्र काशिकाकारः कथयति स्वामी वचने प्रतिषेधानर्थक्यं प्रत्याभिहितत्वात् एवं विचारः अत्र आगतः वर्तते। अग्रे तावत् अत्रैव भाष्यकारः कथयति केन गुणः स्वार्थिकः कन विहितः। अत्र केन पुनः स्वार्थिकः कन विहितः। अत्र स्वार्थिक कन केन सूत्रेण विहितः वर्तते। एतदेव ज्ञापकम् अनुमास्यते यत् भवति स्वार्थिक कन प्रत्यय स्वार्थिक कन प्रत्यय भवति तत्र यत् उच्यते एवं हि सूत्रम् अभिन्नतरकं भवति। एवं अग्रे तत्र विचारः भवति बृहति शब्दात् शब्दाने वर्तमानात् स्वार्थे कर्म प्रत्ययः भवति। तो एवं अत्र बृहतिका इति शब्दः अत्र दत्तः अत्र प्रत्यय कृते सति आगच्छते इति किं बृहति छन्दः। अत्र बृहति शब्दस्य शब्दात् शब्दस्य ज्ञानम् अत्र कारितं वर्तते। तो एवं अत्र न स्वामी वचन इति सूत्रस्य व्याख्यानम् अत्र विद्यते। काशिकाकारः भाष्यकारः अत्र कीदृशं व्याख्याति सूत्रमिदम् अत्र विचारयामः वयं। स्वामी वचने प्रतिषेधानर्थक्यं प्रकृत्यभिहितत्वात्। स्वामी वचने प्रतिषेध से अनर्थक्यं प्रतिषेध का अनर्थक कहना चाहिए। क्यों का प्रत्याहितत्वात्। तो एवं अत्र विचारः भवति। तो एवं अग्रे अत्र उच्यते स्वामी वचने प्रतिषेधः अनर्थकः किं कारणं प्रकृत्यभिहितत्वात् प्रकृत्यैव तस्य अर्थस्य विहितत्वात्। अत्र स्वामी वचने यः प्रतिषेधः अत्र विहितः सः अनावश्यकः अर्थात् तस्य प्रयोजनं नास्ति। प्रकृत्या अभिहितः सः अर्थः इति कृत्वा कन्न भवति। यतो हि प्रकृत्या एव सः अर्थः अभिहितः कथितः अतः उक्तार्थानां प्रयोगः इति रीत्या अत्र कन् प्रत्ययस्य विधानं न भवितुमर्हति इत्थम् अत्र भाष्ये प्रतिपादितम्। अग्रे तावत् सूत्रं यद्वर्तते यस्य व्याख्या करणीया अस्ति तत्सूत्रं वर्तते अषडक्षाशीतग्वलं कर्मालं पुरुषादित्र पदार्थः। एवं एतस्य व्याख्यानं अषडक्ष आशितंगु अलंकर्म अलम पुरुष इत्येतेभ्यः अध्युत्तर पदाच्च। एवं एतस्य अर्थं प्रस्तौति काशिकाकारः अषडक्ष आशितंगु अलंकर्म अलम पुरुष। एवं एतेषां समेषामपि अग्रे तावत् उच्यते तस्मिन् विषये यत् अषडक्ष आशितंगु अलंकर्म अलम पुरुष इत्येतेभ्यः अध्युत्तर पदात् स्वार्थे ख प्रत्ययः भवति इति पदस्य अत्र उल्लेखः। तो एवं अग्रे उच्यते अविद्यमानानि षडक्षीणि अस्य इति बहुव्रीहि समासः
बर्भूयौ सत्यक्षणो इति सूचितम्। तो एवं अग्रे उच्यते बहुव्रीहौ सत्यक्षणो, बहुव्रीहौ अपि सत् एवं अक्षि शब्द से ग्रहण भवति इति सच प्रत्यय भवति, तथा ख प्रत्यय उपलभ्यते। तो एवं रीत्या अत्र प्रयोगः सञ्जातः है। तो एवं अग्रे तावत् उच्यते यत् बहुव्रीहो सक्षण इति शच तथा ख प्रत्ययः अषडक्ष क्षीणः मंत्रः एवं यो द्वाभ्यामेव क्रियते न बहुभिः इति तस्य तात्पर्यं जायते। अग्रे तावत् आशितः गावः अस्मिन् अरण्येति आशितं गवीनम् अरण्यम्, अत्र निपातनात् पूर्वपदस्य मुमागमः जातः। अलं कवन अलम पुरुष इत्यादि स्थलेषु अत्र पर्यादयो ग्लानाद्यर्थे चतुर्थ्या इति वार्तिकेन अत्र समासः भवति। अलंकर्मणे अलंकर्मिणः अलम पुरुषाय अलम पुरुषिण इति तत्र प्रयोगः वर्तन्ते। अध्युत्तरपदः यः तत्पुरुषः वर्तते तत्र अधिशब्दः शौण्डादिगणे पठितः वर्तते। तेन अत्र राजा धीनः नित्यश्चायं प्रत्ययः उत्तरत्र विभाषा ग्रहणात्, तो अन्येपि स्वार्थिकाः नित्याः प्रत्ययाः विस्मर्यन्ते। संवादयः प्राक्कनादयश्च तत्र प्राक्कनादयश्च प्राग्बुनः भवन्ति, आमादयः प्राग्मयेड् भवन्ति। एवं बृहति जात्यन्तात् अत्र समासान्तः प्रत्ययः। तो एवं रूपेण एतस्यापि व्याख्यानम् अत्र कृतं वर्तते काशिका ग्रन्थे। भाष्यकारोऽपि अत्र सम्यक् विचार्यते तस्मिन् सूत्रे। सः कथयति यत् अध्युत्तरपदात् प्रत्ययविधानानुपत्तिः विग्रहाभावात्, विग्रहस्य अभावात् अत्र प्रत्ययविधानानुपत्तिः स्यात्। यतो हि अध्युत्तरपदात् प्रत्ययविधेः अनुपत्तिः वर्तते, तस्य कारणं किमर्थी? तो एवं अत्र उच्यते अध्युत्तरपदात् प्रत्ययविधेः अनुपत्तिः तस्य कारणं भवति विग्रहाभावात्, तस्य विग्रहः न भवितुमर्हति। विग्रह पूर्विका तद्धितोत्पत्तिः भवति, न च अध्युत्तरपदेन विग्रहः दृश्यते। अध्युत्तरपदेन विग्रहः दृश्यते तर्हि कथं भवान् कथयति तो विग्रहः न दृश्यते? उच्यते तस्मात् तत्रेदम् इति सधीनर, अर्थात तस्मात् तत्रेदम् इति सधीनर प्रत्ययः वक्तव्यः तेन रजनीदम् राजाधीनम् इति प्रयोगः सिद्ध्यते। यदि अत्र सधीनर क्रियते सकार से संज्ञा न प्राप्नोति, इह च श्रियधीनः भ्वधीनः इत्य अंगसंज्ञा प्राप्नुयाति इवं अत्र स्वार्थे। तो एवं अत्र उच्यते। तो अत्र हिरधीनः श्रु भ्रूधीनः इत्यत्र अंगस्य इयं उवंग इत्यनयोः अत्र प्राप्तिः भवति, किन्तु अत्र उच्यते तत् एवं न सूत्रं च भिद्यते इत्युक्ते सूत्रभेदः स्यात्। तदा उच्यते सूत्रभेदो न भवेत्, भवतु वयं सिद्धांत विषये भेदं स्वीकुर्मः, तेनैव कार्यं स्यात्। अतः अत्र सूत्रभेदः नाङ्गीकरणीयः। यथा न्यासमेव अस्तु, ननु चोक्तम् अध्युत्तरपदात् प्रत्ययविधानानुपत्तिः विग्रहः भवति इत्युच्यते इति भवता कथनं स्यात्? तदा उच्यते नैष दोषः अस्ति कारणं येन अत्र विग्रहः न भवति। अतः कारणमस्ति येन विग्रहः न भवति। किं कारणं? नित्यप्रत्ययो। अयं प्रत्ययः नित्यः वर्तते। के पुनः नित्यप्रत्ययाः भवन्ति? उच्यते तमादयः प्राक्कनः, तम अग्रे तम इति धर्मम् आदाय अनन्तरम् अत्र उच्यते यत्
अत्र उच्यते सधीनर प्रत्ययकृत साध एवं च श्रेयधीना भ्रूधीना इत्येवं विषय सूत्र विषये पूर्वं तु आगता यत् सूत्र भेदः स्यात् उच्यते यथान्यासो सूत्रमस्तु उच्यते ननु चोक्तम् अध्युत्तर पदात् इति प्रत्यय विधानानुपत्ति विग्रह भावति भवान् कथयन् तत्कथं ते अयं दोषः नास्ति अस्ति कारणं येन अत्र विग्रहः न दृश्यते किं कारणमस्ति नित्य प्रत्यय अयं प्रत्ययः नित्यः भवति न कदाचिदपि प्रकृति स्वरूपं दृश्यते इति कृत्वा अत्र पृथक्तया इति कृत्वा अत्र न भवति अतः नित्यः प्रत्ययः भवति के पुनः नित्य प्रत्ययाः वर्तन्ते तमादयः प्राक्कन तमादि प्रत्ययः प्राक्कन पर्यन्तम् ज्ञादयः प्राग् बुनः पर्यन्तम् ज्ञादयः प्रत्ययः बुन प्रत्ययम् अभिव्याप्य वर्तन्ते एवमेव अत्र आमादयः प्राग् मयट आमादि प्रत्ययः मयट प्रत्ययात् प्राग् भवन्ति एवं बृहति जाति अंतरा तो एवं एतेषां विषये अत्र भाष्येपि अत्र विचारः कृतः वर्तते भाष्ये अग्रेपि यत्र विचारयति यत् अध्युत्तर पदात् इति वार्तिकस्य प्रकृत्यनुपपत्तिः अत्र प्रदर्शयति एवं तर्हि नायं प्रत्यय विधि रूपावलभ्यते अत्र प्रत्यय रूपा विधि अत्र न उपलभ्यते किं कारणं प्रकृति रूपा लभ्यते अत्र प्रकृति अध्युत्तर पदा प्रकृति नास्ति किमस्ति विग्रहो विग्रहवान एवं तत् विग्रहभाव किं कारण विग्रहभावात् विग्रह पूर्विका समास प्रवृत्ति न च अधिना विग्रह दृश्यते एवं तर्हि बहुव्रीहि भविष्यति किं कृतं भविष्यति अर्थात् कया रीत्या भवति किं कया पद्धत्या स्यात् तदा उच्यते भवति कश्चित् अस्वपद विग्रहोऽपि अस्वपद विग्रहो भवति तो अस्वपद विग्रहोऽपि बहुव्रीहि समासः भवति शोभनं मुखम् अस्याः तो अत्र यद्यपि सुशब्दात् समासः भवति किन्तु विग्रहः शोभन शब्दात् भवति तो शोभनं मुखम् अस्याः इति सुमुखी इति वक्तुं शक्यते अग्रे तावत् भवति यह च अत्रापि कश्चन नूतनः विचारः आयाति तत्र किम् एवं तर्हि बहुव्रीहिर्भवति भविष्यति किं कृतं भविष्यति भवति कस्मित् अस्वपद विग्रहो बहुव्रीहि इति कृत्वा अत्र शोभनमुखम् अस्याः सुमुखी इत्यत्र भवति उच्यते अत्र अपि दोषः नास्ति इह हि महदधीनम् इत्यात्वकपौ प्रसज्येताम् मदधीनम् इत्यत्र आत्मस्य कप इत्यस्य च प्रसक्ति स्यात् एतदर्थम् इत्थं क्रियते एवं तर्हि अव्ययी भावः एवमेव तत्र तत्पुरुष समासः अत्र भवति पूर्णिपातश्चायते राजन्तादिषु पाठः अत्र एतस्य क्रियते अथवा सप्तमी समासः अत्र अङ्गीकरणीयः अधिशौण्डादिषु अधि इति प्राकृतिक सुबन्तस्य अत्र एव रूपेण अत्र परिकल्प्यते इत्थम् अत्र भूयान् विचारः सञ्जातः कैयटग्रन्थेषु तो एवं एतत् सूत्रमपि पूर्णतां गच्छति अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।